सुरभिस्तोत्रम्। महेन्द्र उवाच नमो देव्यै महादेव्यै सुरभ्यै च नमो नमः। गवाम्बीजस्वरूपायै नमस्ते जगदम्बिके। नमो राधाप्रियायै च पद्मांशायै नमो नमः। नमः कृष्णप्रियायै च गवाम्मात्रे नमो नमः। कल्पवृक्षस्वरूपायै सर्वेषां सततं परं श्रीदायै धनदायै च बुद्धिदायै नमो नमः। शुभदायै प्रसन्नायै गोप्रदायै नमो नमः। यशोदायै सौख्यदायै धर्मज्ञायै नमो नमः। स्तोत्रस्मरणमात्रेण तुष्टा हृष्टा जगत्प्रसूः आविर्बभूव तत्रैव ब्रह्मलोके सनातनी। महेन्द्राय वरं दत्त्वा वाञ्छितं सर्वदुर्लभं जगाम सा च गोलोकं ययुर्देवादयो गृहम्। बभूव विश्वं सहसा दुग्धपूर्णं च नारद दुग्धाधृतं ततो यज्ञस्ततः प्रीतिः सुरस्य च। इदं स्तोत्रं महापुण्यं भक्तियुक्तश्च यः पठेत् स गोमान् धनवांश्चैव कीर्तिवान् पुण्यवान् भवेत्। सुस्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः इहलोके सुखं भुक्त्वा यात्यन्ते कृष्णमन्दिरम्। सुचिरं निवसेत् तत्र कुरुते कृष्णसेवनं न पुनर्भवनं तस्य ब्रह्मपुत्र भवेत्। इति श्रीब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे महेन्द्रकृत सुरभिस्तोत्रसम्पूर्णम्।